श्रीलक्ष्मीनारायणहृदयम्। ॐ श्री श्रीमते रामानुजाय नमः। श्रीनारायणहृदयम्। हरिः ॐ। अस्य श्रीनारायणहृदयस्तोत्रमहामन्त्रस्य भार्गवऋषिः, अनुष्टुप् छन्दः, लक्ष्मीनारायणो देवता, नारायणप्रीत्यर्थे जपे विनियोगः, करन्यासः, नारायण परं ज्योतिरिति अङ्गुष्ठाभ्यां नमः, नारायण परं ब्रह्मेति तर्जनीभ्यां नमः, नारायण परो देव इति मध्यमाभ्यां नमः, नारायण परं धामेति अनामिकाभ्यां नमः, नारायण परो धर्म इति कनिष्ठिकाभ्यां नमः, विश्वं नारायण इति करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। नारायण परं ज्योतिरिति हृदयाय नमः, नारायण परं ब्रह्मेति शिरसे स्वाहा, नारायण परो देव इति शिखायै वषट्, नारायण परं धामेति कवचाय हुं, नारायण परो धर्म इति नेत्रत्रयाय वौषट्, विश्वं नारायण इति अस्त्राय फट्, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। उद्यत् आदित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्यायेल्लक्ष्मीपतिं हरिं। त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्तभोगी, तन्मध्ये भूमिपद्माङ्कुशशिखरदलं कर्णिकाभूतमेरुं, तत्रत्यं शान्तमूर्तिं मणिमयमकुटं कुण्डलोद्भासिताङ्गम्, लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयाम। अस्य श्रीनारायणहृदयस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, नारायणो देवता, नारायणप्रीत्यर्थे जपे विनियोगः। ॐ नारायण परं ज्योतिरात्मा नारायण पर, नारायण परं ब्रह्म नारायण नमोऽस्तु ते, नारायण परो देवो धाता नारायण पर, नारायण परो धाता नारायण नमोऽस्तु ते, नारायण परं धाम ध्यानं नारायण पर, नारायण परो धर्मो नारायण नमोऽस्तु ते, नारायण परो देवो विद्या नारायण पर, विश्वं नारायण साक्षात् नारायण नमोऽस्तु ते, नारायणाद्विधिर्जातो जातो नारायणाद्भव, जातो नारायणाद् इन्द्रो नारायण नमोऽस्तु ते, रविर्नारायणस्तेज चन्द्रो नारायणो मह, वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते, नारायण उपास्य स्याद् गुरुर्नारायण पर, नारायण परो बोधो नारायण नमोऽस्तु ते, नारायणफलं मुख्यं सिद्धिर्नारायणः सुखम्, हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तु ते, निगमावेदितानन्त कल्याणगुणवारिधे नारायण नमस्तेऽस्तु नरकार्णवतारक, जन्ममृत्युजराव्याधि पारतन्त्र्यादिभिः सदा दोषैरस्पृष्टरूपाय नारायण नमोऽस्तु ते, वेदशास्त्रार्थविज्ञान साध्यभक्त्येकगोचर नारायण नमस्तेऽस्तु मामुद्धर भवार्णवात्, नित्यानन्द महोदार परात्पर जगत्पते नारायण नमस्तेऽस्तु मोक्षसाम्राज्यदायिने, आब्रह्मस्तम्भपर्यन्तम् अखिलात्ममहाश्रय। सर्वभूतात्मभूतात्मन्नारायण नमोऽस्तु ते। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेऽस्तु प्रलयोदकषायिने। निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेऽस्तु त्वां विना न हि मे गति। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेऽस्तु पुनस्तेऽस्तु नमो नमः। अथ प्रार्थना। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेर्यमाणानां त्वया प्रेरितमानस। त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनम् नानोपासनमार्गाणां भवकृद्भावबोधक भावार्थकृद्भवातीतो भव सौख्यप्रदो मम। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितम् त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी। त्वमेव तां पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतम् त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम्। यावत् सांसारिको भावो मनस्तो भावनात्मक तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो। पापिनामहमेकाग्रो दयाळूनां त्वमग्रणी दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाहं नैव सृष्टश्चेत् न स्यात् तव दयाळुता आमयो वा न सृष्टश्चेत् औषधस्य वृथोदय। पापसङ्गपरिश्रान्त पापात्मा पापरूपदृक् त्वदन्यकोऽत्र पापेभ्य त्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देव देव। प्रार्थनादशकं चैव मूलाष्टकमतः परम् यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदम् लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतम् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वदा। एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदम् जपेत् सङ्कलितं कृत्वा सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परम् लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत्। तद्वद्धोमादिकं कुर्यात् एतत् सङ्कलितं शुभम्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं शुभम्। लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितम्। सर्वान् कामानवाप्नोति आदिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत्। इति गुह्यतमं शास्त्रं प्रोक्त ब्रह्मादिभिः पुरा। लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधी। तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधी। यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकम्। भूतपैशाच।